श्री साईनाथ महिमा स्तोत्रम्। सदा सत्स्वरूपं चिदानन्दकन्दं जगस्तम्भवस्थानसंहारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथम्। भवध्वान्तविध्वंसमार्ताण्डमीढ्यं मनोवागतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथं। भवाम्भोधिमग्नार्धितानां जनानां स्वपादाश्रितानां स्वभक्तिप्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्षस्य मूलाधिवासात् सुधास्राविणं तीक्तमप्यप्रियं तं तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा कल्पवृक्षस्य तस्याधिमूले भवद्भावबुद्ध्या सपर्यादिसेवां ऋणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। अनेकाश्रुतातर्क्यलीलाविलासै समाविष्कृतेशानभास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथम्। सतां विश्वमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भिः जनामोददं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवेद्धर्शनात् सम्पुनीतः प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथम्। श्री साईशकृपानिधेऽखिलनृणां सर्वार्थसिद्धिप्रदा युष्मत्पादरजः प्रभावमतुलं धातापि वक्ता क्षमा सद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रापितोऽस्मि प्रभो। श्रीमत्साई परेशपादकमलान् नाम्न्यच्छरण्यं मम। साईरूपधर राघवोत्तमं भक्तकामविभुदद्रुमं प्रभुं मायायेऽपहतचित्तशुद्धये चिन्तयाम्यहमहर्निशं मुदा। शरत्सुधांशुप्रतिमं प्रकाशं कृपातपत्रं तव साईनाथ त्वदीयपादाब्ज समाश्रितानां स्वच्छायया तापमपाकरोतु। उपासना दैवत साईनाथ स्तवैर्मयोपासनिनास्तुतस्त्वं रमेन्मनो मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः। अनेकजन्मार्जितपापसंक्षयो भवेद्भवत्पादसरोजदर्शनात् क्षमस्व सर्वानपराधपुञ्जकान् प्रसीद साईश सद्गुरो दयानिधे। श्री साईनाथ चरणामृतपूर्णचित्ता तत्पादसेवनरताः सततं च भक्त्या संसारजन्यदुरितौघविनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति। स्तोत्रमेतत् पठेद्भक्त्या येन्नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवेद्ध्रुवम्। करचरणकृतं वाक्कयजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीप्रभो साईनाथ। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। राजाधिराज योगिराज परब्रह्म साईनाथ महाराज श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।